ॐ नमः सिद्धेभ्य, ॐ नमः सिद्धेभ्य, ॐ नमः सिद्धेभ्य। ॐ जय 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 नमोऽस्तु नमोऽस्तु नमोऽस्तु। नमो अरिहन्तरव नमो सिद्धाण नमो आयरियाणं नमो अजायाणं नमो लोवे सवसवणं। ॐ ह्रीं नमः। पुष्पाञ्जलि क्षिपामि। चत्तारि मङ्गलं हरिहन्तमङ्गलं तीर्थमङ्गलं साहु मङ्गलं केवलि पर्वतो धम्मो मङ्गलं चत्तारि लोसुत्तमायन्तरो सुत्तमा तीर्थलोत्तमा साहु लोत्तमा केवलि पर्वतो धम्मो लोत्तमो। चत्तारि शरणं पवचामि अयन्ते शरणं पवचामि सिद्ध शरणं पवचामि साहु शरणं पवचामि केवलि पर्वतं धम्मं शरणं पवचामि। ॐ नमो हरते स पुष्पाञ्जलि क्षिपामि। अपवित्र अपवित्र वा सुस्थितो दुस्तपि वा ध्यायेत् पञ्च नमस्कारं सर्वपापैः प्रणोच्यते। अपवित्र पवित्र वा सर्वावस्थां गतोऽपि वा ये सम्भयपरातनं सर्वान्तरे शुचि अपराजितमन्त्रोऽयं सर्वविघ्नविनाशिना मङ्गलेषु च सर्वेषु प्रथमं मङ्गलं मत। यस्य पञ्चनमोकारो सर्वपापपराशनो मङ्गलारं च सर्वेषु परमं वै मङ्गलम्। नित्यम् अक्षरं ब्रह्मवाचिकं परमेष्टिना सिद्धचक्रस्य सद्बीजं सर्वतः प्रमामयं कर्माष्टकविनिर्मुक्तं मोक्षलक्ष्मीनिकेतनं सम्यक्त्वादि गुणोपेतं सिद्धचक्रं नमाम्यहम्। विवनोदप्रव्यान्ति शाकिनीभूतपन्नग विषं निर्विष्टां याति तुवे माने जिनेश्वरे। पुष्पाञ्जलि क्षिपामि। उदकचन्दन ताण्डूल पुष्पकषे चल सुदीप स्वरूप फलादकरि धवल मङ्गल गान रवाकुले जिनग्रहे कल्याणमां यजे। ॐ ह्रीं भगवतो गर्भजन तप ज्ञान निर्माण कल्याण कैक्यवर्गं निर्पान्ति स्वाहा। उदक चन्दन तन्दर पुष्प करे चर सुदीप सुदूप फलाद कर धवल मंगल गान रवाकुले जिन ग्रहे निरत अम्यजे। ॐ ह्रीं अनंत सिद्धाचार्य पाद्य साधुभ्यो अर्घं निर्पान्ति स्वाहा। उदक चन्दन तन्दूल पुष्प करे चर सुदीप सुधूप पराद करे धवल मंगल गान रवाकुले जिन ग्रहे जिन नाम महं यजे। ॐ ह्रीं भगवती अष्टाधिक सहस्रनामेभ्यो अर्घं निर्पान्ति स्वाहा। श्रीमाजिनेन्द्र भविवान्द जगात्रयेशं सद्वादनायक मनत चतोष आर्यं श्रीमूलसङ्घसदृशां सुकृत्कहेतु जनेन्द्र यज्ञविधिरेश मया विदायि। स्वस्ति ते लोकगुरुवे जिनपुङ्गवाय स्वस्ति स्वभाव महिमोदय सुस्थिताय स्वस्ति प्रकाश सहजोजित धर्मायाय स्वस्ति प्रसन्न ललिताद्भुत वैभवाय स्वस्ति त्वशद्विमल्बोध सुधा प्रभाय स्वस्ति स्वभाव प्रभाव विभासकाय स्वस्ति त्रिलोकविततैकचिद्युत्क्रमाय स्वस्ति त्रिकाल सकलायत विस्थिताय। द्रवस्य शुद्धिमधिगम्य यथानुरूपं भवस्य शुद्धिमधिकामधिगन्तु कामः। आलम्बनानि विविधानयबलं व्यवर्ग भूतात् यज्ञपुरुषस्य करोमि यज्ञम्। सहत्पुराणपुरुषोत्तमपावनानि वस्तु न यो नखिलमेक एव। अस्मिन् जलद्विमलकेवलबोधवान् पुण्यं समग्रमे कामना जुहोमि। ॐ ह्रीं विधियज्ञप्रतिज्ञानाय प्रतिमाग्रे पुष्पाञ्जलि क्षिपामि। श्री विश्वना स्वस्ति स्वस्ति श्री अजिता श्री शम्भ स्वस्ति स्वस्ति श्री अभिनन्दन श्री समति स्वस्ति स्वस्ति श्री पदम प्रभु श्री सुपार्श्व स्वस्ति स्वस्ति श्री चंद्र प्रभु श्री पुष्पदंत स्वस्ति स्वस्ति श्री शीतलनाथ श्री श्यांस स्वस्ति स्वस्ति श्री वासुपूज श्री बिमला स्वस्ति स्वस्ति श्री अनन्नाथ श्री धर्म स्वस्ति स्वस्ति श्री शांतिनाथ श्री कुंत स्वस्ति स्वस्ति श्री हरनाथ श्री मल्ल स्वस्ति स्वस्ति श्री मुनिसर्थ श्री नमे स्वस्ति स्वस्ति श्री नेमिनाथ श्री पार्श्व स्वस्ति स्वस्ति श्री वर्धमान। इति आशीर्वाद पुष्पांजलि क्षिपामि। नित्य प्रकम्बद बुध केवलोद स्फुरन्मय प्राय शुद्ध बोध दिव्यावधि ज्ञान बल प्रबोध स्वस्ति क्रियाशु परमशियो न। ॐ नमः सिद्धेभ्य ॐ नमः सिद्धेभ्य।